నారాయణీయం దశకం 70 इति त्वयिरसाकुलं रमितवल्लभे वल्लवाः कदापि पुरमम्बिकाकमितुरम्बिकाकानने समेत्य भवता समं निशिनिषेव्य दिव्योत्सवं सुखं सुषुपुरग्रसीद्व्रजपमुग्रनागस्तदा न समुन्मुखमथोन्मुखैरभिहतेऽपि तस्मिन् बलात् अमुञ्चति भवत्पदे पाहि पाहीति तैः तदा खलु पदा भवान् समुपगम्य पस्पर्शतं बभौ स च निजां तनुं समुपसाद्य वैद्याधरीं स्वदर्शनधरप्रभो ननु सुदर्शनाख्योऽस्म्यहं मुनीन् क्वचिदपाहसं त इह मां व्यदुर्वाहसं भवत्पदसमर्पणादमलतां गतोऽस्मीत्यसौ स्तुवन्निजपदं ययो व्रजपदं च गोपा मुदा कदापि खलु सीरिणा विहरति त्वयि स्त्रीजनैः जहारदनदानगस किल शङ्खचूडो बलाः अतिद्रुतमनुद्रुतस्तमत मुक्तनारीजनं रुरोजितशिरोमणिं हलभृते च तस्या ददाः दिनेषु च सुहृज्जनैः सह वनेषु लीलापरं मनोभवमनोहरं रसितवेणुनादामृतं भवन्तममरीदृशाम् अमृतपारणादायिनं विचिन्त्य किमुनालपन् विरहतापि ताः गोपिकाः भोजराजभृतकस्त्वत कच्चित् कष्टदुष्टपददृष्टिररिष्टः निष्ठुराकृतिरपष्टुनिनादः तिष्ठते स्म भवते वृषरूपी सक्वरोत जगति धृतिहारी मूर्तिमेष बृहतीं प्रददानः पङ्क्तिमासु परिपूर्ण्य पशूनां छन्दसां निधिमवाप भवन्तम् तुङ्गशृङ्गमुखमास्वभियन्तं सङ्गृह्य सरभसादभियन्तं भद्ररूपमपि दैत्यमभद्रं मर्दयन्न मदयः सुरलोकं चित्रमद्य भगवन् वृषघातात् सुस्थिराजनिवृषस्थितिरुर्व्यां वर्तते च वृषचेतसि भूयान् मोदयेत्यभिनुतोऽसि सुरैस्त्वम् औक्षकाणि परिधावत दूरं वीक्ष्यतामयमिहोक्षविभेदी इत्थमात्तः सितैः सह गोपैः गेहगस्त्वमववातपुरेशा नारायण अखिलगुरो भगवन्नमस्ते।